प्रियप्रेक्षकाः, अत्र श्रीमते वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतौ 38 श्लोकौ अत्र अहं पठामि। यद्यप्येते न पश्यन्ति लोभोपहत चेदसः कुलक्षयकृतं दोषं मित्रद्रोहे च पादकं कथं न ज्ञेयमस्माभिः पापादस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। अथ अनयोः श्लोकयोः पदच्छेदः। यद्यपि एते न पश्यन्ति लोभोपहत चेदसः कुलक्षयकृतं दोषं मित्रद्रोहे च पादकं कथं न ज्ञेयम् अस्माभिः पापाद् अस्माद् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन। अथ श्लोकयोः अन्वयः। हे जनार्दन, लोभोपहत चेदसः एते कुलक्षयकृतं दोषं मित्रद्रोहे पादकं च यद्यपि न पश्यन्ति कुलक्षयकृतं दोषं प्रपश्यद्भिः अस्माभिः अस्माद् पापाद् निवर्तितुं कथं न ज्ञेयम्। अथ श्लोकस्य अस्य सारांशः। लोभाद् अविवेकिनः तेषां कुलक्षयदोषाः बन्धुद्रोहपापाश्च विजानन्ति, तथापि कुलक्षयनाशोन्मुखान् दोषान् सम्यक् विजानन्तः वयं पापादस्माद् निवर्तयितुं मार्गं चिन्तयेम। धन्यवादः।